यत्रैवरङ्गपदिना बहुमानपूर्वं नित्रालुना अभिनियतं निहिता कडक्षा प्रायेण देवी भव दिव्यपते सयोगात् कोदावरी जगदितं पयसा पुनीते यस्यां समेत्य समयेषु क्षिरं निवासात् भगीरधि अधिप्रहृदयोभिभवन्ति पुण्यागा नाकेशयसुदनुभक्षिरदगतं ते जातस्वयं वरपदि पुरुषपुराणगा एवं विता समुचितं प्रणयं भवत्या सन्दर्शयन्ति परिहासकिरसखीनां त्वद्भुक्तमाल्यसुरभिकृतचारुमूलेः हित्वा भुजान्धरगतामपि वै जयन्तीं पत्युस्तवेश्वरिमितप्रतिकात लोलागा पत् हातवत्र रुचिमा रचयन्ति भृङ्गाग कृतयङ्गमा अपि रागान्विधा अभि ललिता अभि गणोत्तरा अभि मौलिस्रजा तव मुकुन्द किरीटपाजा को खलु वै जयन्ती त्वन्मौळिदा मणिविभो शिरसा स्वच्छन्दकल्पितसपीदि स्वच्छन्दकल्पितसपिधिसप्रमोदाः मञ्जुस्वना मधुलिहो विदतुस्वयं ते स्वायं वरं कमपि मंगल दूद्य रामानुजदासन् अडियेन रामानुजदासन् दासन। अडियेन रामानुज दासन। इप्पनम्बं गोधास्तुदी सेविक्लाँ। विस्वाय मानर जल्सा कमलेन नापो। वक्षस्तलेच चन्दनेन आमोदितो अपि निगमैर्विपुरं क्रियुक्ते तत्ते न तेन शिरसा तव सूढा सुडभेन परिगृह्य तवोत्तरीयं मालामवि क्वदलकैरदिवास्य दत्तां प्रायेण रङ्गपदिरेश पिबति रोदे सौमज्ञ सम्पदभिषेक महादिकारं तुङ्गैरकृत्रिमगीरस्वयमुत्तमाङ्गैः यं सर्वगन्धै दिशादरमुद्वहन्ति आमोदमन्यमधिगच्छति मालिकाभिः सो अभि त्वदीयकुटिलालकवासिदभिः धन्ये समस्त जगताम्बितुरुत्तमाङ्गे त्वन् मूलिमाल्यर माल्यपरसंबरे न भूयघा ीवरस्रजमिबाध तदि त्वदीया कराणि बहुमान, विलोकितानि रङ्गेश्वरस्य तव च प्रणयानुबन्धात् अन्योन्यमाल्य परि ृद्धिमविष्टुवन्दहा पाचालयन्ति वसुदे रसिका स्त्रिलोकीं न्यूनादिगत्वसमदाविशयैर्विभातैः दूर्वादळप्रदिमया तवदेह गान्त्या को रोचनारुचिरया सरुचेन्दिराया गा आसीतनुजिदसिका वळकण्डशोभं माङ्गल्यतं प्रणमतां मधुवैरि गात्रम् अडियन् रामानुजदासन्